ओम श्री अष्टलक्ष्मी ध्यान श्लोकाः। द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासन संस्थितां पुष्पतोरण संयुक्तां प्रभामण्डलमण्डितां सर्वलक्षण संयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटी चारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे। जटा मुकुट संयुक्तां स्थिरासन समन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कंचुकं सनवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये। चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभां अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्वितां अब्जैदैकराम्भोजां अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणसौभाढ्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डमुकुटां भजे। द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासन संस्थितां पुष्पतोरण संयुक्तां प्रभामण्डलमण्डितां सर्वलक्षण संयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटी चारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे। जटा मुकुट संयुक्तां स्थिरासन समन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कंचुकं सनवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो
बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभां अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्वितां अब्जैदैकराम्भोजां अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणसौभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डमुकुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं
सकञ्चुकस्तनिं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलां अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके केटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभा सौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभां अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्वितां अब्जैदैकराम्भोजां अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणसौभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डमुकुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलां ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनिं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलां अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके
खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभा सौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभाम् अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्विताम् अब्जैदैकराम्भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणसौभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डं कुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभा सौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभाम् अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्विताम् अब्जैदैकराम्भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां
लाव्यमानां महाश्रियं सर्वाभरणशोभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रह नारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डं कुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासन संस्थितां पुष्पतोरण संयुक्तां प्रभामण्डलमण्डितां सर्वलक्षण संयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुट संयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभां अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्वितां अब्जैदैकराम्भोजां अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणशोभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रह नारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डं कुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासन संस्थितां पुष्पतोरण संयुक्तां प्रभामण्डलमण्डितां सर्वलक्षण संयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव
पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभां अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्वितां अब्जैदैकराम्भोजां अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणशोभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डं कुटां भजे द्विभुजां च त्रिनेत्रां च साभ्यां वरदान्वितां पुष्पमालाधरां देवी अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवी मुकुटिचारुबन्धनां सौन्दर्यनीलयां शक्तिं आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्वितां अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्वीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वर्यदयो बालसेनानिशङ्काशां करुणापूरिताननां महारज्ञानीं च सन्तान् लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं कर्दये चाब्जं ददतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च
दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलां अम्बुजं चेक्षुशालीं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मन्मत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशिं च किरीटमुकुटोज्ज्वलां श्यामाङ्गी कोमलाकारां सर्वाभरणभूषितां शङ्खपाशं तदा चक्रं भयं सव्यहस्तके खेटकं चाकुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभा सौन्दर्यशोभितां हंसारूढां स्मरे देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तृप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्वीततरां शुभाम् अभयं वरदं चैव भुजयो सव्यवामयो चक्रं शूलं च बाणं च शङ्खं चापं कपालकं ददतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां दिनेत्रां च वराभयकरान्विताम् अब्जैदैकराम्भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां लाव्यमानां महाश्रियं सर्वाभरणसौभाढ्यां शुभ्रवस्तोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वर्योर्दयो आपदादलं विवशनां करण्डं भजे। इति श्री अष्टलक्ष्मी ध्यान श्लोकाः सम्पूर्णम्।